Please like and subscribe to Nisha's Classics and press the bell icon. ॐ नमः शिवाय। अथ शनिप्रदोषमहिमावर्णनं। शिवपार्वतीसंवादे। श्रीमहादेव उवाच। त्रयोदशी प्रदोषेभ्यो मन्दवारेण संयुतः प्रदोषो मे महाप्रीतिदायकः शङ्करी प्रियो। शनिप्रदोषे सम्प्राप्ते शुक्ले कृष्णेऽथवा शिवे पक्षद्वये त्रयोदश्यां निराहारो भवेदथ। ब्रह्मचारी गृही भिक्षुर्वनी नारी नरोऽपि नित्यं नैमित्तिकं काम्यमिति त्रेधास्य संस्थितिः। यो यथा कामयेद्वापि द्वादशाब्दं समाचरेत् उद्यापनं चास्य शिवे सोमवारसमो विधिः। कालो हि माघमासोऽस्य श्रावणो वा महेश्वरी शनिप्रदोषयोगेन यदा सम्पद्यते तदा। कुर्यादुद्यापनं चास्य अजन्मानैव माचरेत् विधिमस्य प्रवक्ष्यामि पूजाया शृणुशैलजे। नद्यादौ च नरस्नात्वा शुक्लवासा जितेन्द्रियः प्रक्षाल्य पादावाचम्य यत्वाक्शुद्धमानसः अग्निरित्यादिभिर्मन्त्रैर्भस्मोनोद्धुल्य विग्रहं त्रियायुषत्रिपुण्ड्राङ्क रुद्राक्षाभरणोज्ज्वलः घटीत्रयावशेषेण नित्यकर्म समाप्य च लिङ्गस्य पार्श्वमागत्य कुर्यात् सङ्कल्पपूर्वकं सम्पाद्य पूजासंभारं कालं लब्ध्वा ततं शिवे त्रयोदश्यां दिवा स्थित्वा निराहारो महेश्वरः। नक्तं भोक्ष्यामि देवेश त्राहि मां कृपया हर सर्वपापक्षयकर ऋणदारिद्र्यनाशकः। दुर्लभः शनिवारेण युक्तो मुक्तिप्रदो नृणां प्रदोषो दुर्लभतरस्तत्र पूजापि दुर्लभा। श्रीदेवी उवाच। भगवन् केन विधिना समभ्यर्च महेश्वरं प्रदोषे चास्तदोषे ते शनियुक्ते शिवार्चकै सर्वपापविनिर्मुक्त सर्वान् कामान् वाप्नुयात्। श्रीशिव उवाच। सायं सन्ध्याप्रदोषे तु त्रयोदश्यां शनेर्दिने अब्दच्छे शुक्लकृष्णे वा शिवं दृष्ट्वा महाफलं स्थावरे जङ्गमे वापि लिङ्गे तुङ्गे महेश्वरी उदये द्वादशी किञ्चित् प्रदोषेऽथ त्रयोदशी शिवार्चननेन यत्पुण्यं तत्पुण्यं नान्यधर्मतः। देववादैस्तथान्यैर्वा योगैर्वा किं तपस्यया शनिप्रदोषे लिङ्गार्चा एकबिल्वप्रपूजना। शनिप्रदोषं सम्प्राप्य प्रातःकृत्यं समाप्य च स्नात्वा नद्यां तटाके वा धौतवासा जितेन्द्रियः उपास्य पश्चिमां सन्ध्यां भस्मरुद्राक्षभूषणः शिवागारं प्रविश्याथ वितानसमलङ्कृतं पुष्पमालाव्रतं चारु तौर्यत्रीकविनादितम् उपविश्यासने शुभ्रे प्राणानायम्यवाग्यतः भूतशुद्धिं ततः कृत्वा मातृकाक्षरपूर्वकं मन्त्रन्यासं ततः कृत्वा शिवपीठं समर्चयेत्। आधारशक्तिपूजां च कुर्यादागममन्त्रतः उमामहेश्वरं लिङ्गे स्थाप्य पीठे मनोरमे पञ्चब्रह्मविधानेन देवं ध्यायेद्विचक्षणः मूलमन्त्रात्मकं देवमम्बिकासहितं शिवं ध्यात्वा चावाहयेद्देवं पद्मस्थं पद्मसन्निभं चतुर्भुजं प्रसन्नास्यं वरदाभयपानिकम् अक्षमालाव्रतकरं चन्द्ररेखाविभूषितं नीलकण्ठं त्रीननेत्रं मां त्वां च मध्वामपार्श्वगां सोमधामाननां चारु चञ्चच्चन्द्रकलाधरां प्रसन्नास्यां च सुदतिं ताटकं परिमण्डितां सर्वाभरणशोभाढ्यां वासस्त्रगन्धभूषिताम् एवं ध्यात्वार्चयेद्देवं श्रद्धया परमेश्वरम् अत्रागच्छ महादेव पार्वत्या सह शङ्कर गृहाण मत्कृतां पूजामासनं परमेश्वरी भवायेति शिवे पाद्यं वामायेति तथा च मम अर्घ्यं सद्येति मन्त्रेण सपुष्पं विनिवेदयेत्। अधोरेण शिवे स्नानं वस्त्रं तत्पुरुषेण च ईशानेति च मन्त्रेण उपवीतं प्रकल्पयेत्। यज्ञोपवीतमन्त्रेण दद्यादुत्तरवाससं गन्धमाल्याक्षतान् दद्यान्नमः सोमाय मन्त्रतः
त्र्यम्बकेति मन्त्रेण बिल्वपत्राणि चार्पयेत् इमा रुद्रेति मन्त्रेण अक्षतांश्च समर्पयेत् मानस्तोकेन धूपं च मानो मन्त्रेण दीपकं यच्छं च योश्च मन्त्रेण नैवेद्यं दापयेच्छिवे परिणेति परिवारान् पूजयेत् यतव्रतः ब्रह्माणं भास्करं विष्णुं जयं विजयमेव च दुर्गां गणपतिं चैव यजेत्राचार्यो गतः नन्दिशं क्षेत्रपालं च चण्डेशं भैरवं तथा कैलासादिनाथाद्रिंश्च कपालं शूलमेव च अथ सम्पूज्य विधिवत्मदग्रे वृषभेश्वरं स्तुहि श्रुतेति मन्त्रेण वृषभं धर्मरूपिणं मिढुष्टमेति च स्कन्दं गणानां त्वागणाधिपं सर्वोपचारैर्देवस्य देव्या सह समर्चनं परिवारान् समभ्यर्च तत्तन्मन्त्रैर्विशेषतः महानैवेद्यमीशाय देवसत्त्वेति मन्त्रतः प्रणाम प्रक्रमं चैव निराजनपुरस्सरं छत्रचामरदानं च घण्टातौर्यत्रिकं शिवे तद्यात् प्रसादयेद्देवं क्षम्यतामिति सत्तमे होमं च वाग्यतः कुर्यात् प्रतिष्ठाप्य हुताशनम् अष्टोत्तरसमिद्भिश्च बैल्वाज्यचरुणाशतं शतरुद्रेण जुहुयात् वशेष्यन्त्यपि स्विष्टकृत् ततस्तुवितदेवेशं शङ्करं शशिशेखरम् अथ शिवशिवास्तुतिः भवाय भवनाशाय महादेवाय धीमहि शिवाय नीलकण्ठाय शर्वाय शशिमौलये उग्रायोग्राघनाशाय भीमाय भयनाशिने ईशानाय नमस्तुभ्यं पशूनां पतये नमः यथा समस्ताभयदः पशूनां पाशमोचकः तथा व्रतेन मे तुष्टऋणदौर्भाग्यनाशकः नमो गौर्ये महादेव्ये भवाने ते शिवे नमः शिवप्रदायै शर्वाण्ये सृष्टिस्थित्यन्तहेतवे नमोऽस्त्वार्तिविनाशिन्ये तुभ्यं सर्वभयापहे तुभ्यमानन्दरूपिण्ये नमः कमललोचने विद्यायै वेदमात्रे च वेदशक्तिस्वरूपिणी अम्बिके ते नमो नित्यं ममास्तु वरदः शिवाः इति शिवशिवास्तुतिः इत्युपस्थाय मां देवी पुनः कुर्यात् प्रदक्षिणां कृत्वा सव्यापसेव्येन प्रदक्षिणविधानतः शतमष्टोत्तरं कृत्वा प्रणम्य च पुनः पुनः सव्यापसव्यमानेन सोमसूत्रं न लङ्घयेत् शनैः शनैः क्रमं कुर्यात् परालस्यादिवर्जितः देवं सम्मुखतः कृत्वा ब्राह्मणाश्च विशेषतः प्रदक्षिणं क्रमात् कुर्यात् वृषेण सहितं शिवं यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे एवं प्रदक्षिणं कृत्वा नमस्कृत्य पुनः पुनः गणयित्वा पदं भूयस्तत्कोटिगुणितं भवेत् अङ्गप्रदक्षिणा देवी तत्कोटिगुणोत्तरा प्रतिप्रदक्षिणं कृत्वा साष्टाङ्गं प्रणमेद्भुवि शिवस्याग्रे समे देशे भूमि संलग्नमस्तकः व्रती तु विधिवद्दद्यादर्घ्यमष्टाङ्गसंयुतं गोक्षिरं च कुशाग्राणि घृतं दधी च तण्डुलाः सिद्धार्थकास्तथा दुर्वा गन्धपुष्पाक्षतास्तथा अर्थोष्टाङ्ग इति प्रोक्तस्तदभावे सुमैर्युतः पञ्चामृतं पञ्चगव्यं गन्धपुष्पकुशोदकं फलजालरसं चापि घृताभ्यङ्ग तु कारयेत् भयरोगादिदारिद्र्यपापक्षुदपमृत्यव ऋणशोकं मनस्तापं नश्यन्तु मम सर्वदा मन्त्रेणानेन दत्त्वार्घ्यं त्रिवारं प्रार्थयेच्छिवं प्रसीद देवदेवेश प्रसीद परमेश्वर प्रसीद सोम सर्वज्ञ प्रसीद करुणाकर एवं सम्प्रार्थ्य देवेश मुमां चापि ततो व्रती शनिप्रदोषयोगे मे व्रतं सम्पूर्णतामियात् प्रसादं कुरु देवेश येन मुच्ये ऋणार्णवात् जन्मान्तरसहस्रेषु यद्ऋणं च कृतं मया देवं पितरं मानुषार्षं मुच्ये ऋणचतुष्टयात् अनृणोऽहं भविष्यामि धनाढ्योऽहं भवामि च इत्थं सम्प्रार्थ्य देवेशमाचार्यं पूजयेच्छिवे होमशेषं दापयेच्च गां च दद्यात् तपस्विनीम् अरोगां च सवत्सां च कांसदोहनसंयुताम् अणुमात्रप्रदानेन प्रदोषेथ शनेर्दिने इहामुत्राक्षयं पुण्यं भोगानाप्नोति शाश्वतान् ततो वृषभमभ्यर्च गन्धपुष्पाक्षतादिभिः धूपदीपै च नैवेद्यं ताम्बूलं श्वेतवस्त्रकं वृषाय धर्मरूपाय शिवाय शिवमूर्तये इत्यर्घ्यं प्रार्थ्य दत्त्वा तु प्रार्थयेत्तं यतव्रतः
अण्डं स्पृष्ट्वा जपेन्मन्त्रमिन्मतस्य वृषस्य च शृङ्गमध्ये शिवं दृष्ट्वा ममाहितमना शिवे धर्मस्त्वं वृषरूपेण जगदानन्दकारकः अष्टमूर्तेरधिष्ठाता त्वमत्पाहि मामधात् पृथिव्यां यानि तीर्थानि सागरान्तानि यानि वै अण्डमाश्रित्य तिष्ठन्ति प्रदोषे गोवृषस्य च पूर्यात्तद्वृषणं स्पृष्ट्वा शङ्करस्य विलोकनं प्रदोषे शङ्करं दृष्ट्वा वृषशृङ्गान्तरे शिवे ब्रह्महत्यायुतं नशेन्मुक्तिं भुक्तिं च विन्दति एवं दृष्ट्वा तु भुञ्जीत शाम्भवे क्षारवर्जितं व्रतं समर्प्य देवाय मन्त्रेणानेन शाम्भवी व्रतेनानेन चीर्णेन प्रसन्नो भव शङ्कर त्वद्भक्तिं परमं ज्ञानं मुक्तिं चैव प्रयच्छ मे अज्ञानाज्ञानतो वापि यत्कृतं पूजनं तव शनिप्रदोषयोगेऽस्मिन् तदस्तु प्रीतिकृत्तव एवं कृत्वा व्रतं भक्त्या सम्पूज्य शिवमम्बिकां सर्वज्ञत्वमवाप्नोति मम लोकं स विन्दति इदं व्रतं सप्तकृत्वो यः करोति जितेन्द्रियः महत्फलमवाप्नोति ऋणकोट्या विमुच्यते एकविंशतिकृत्वस्तु व्रतमेतत् सुदुर्लभं पुत्रान् लल्लभते लोके भुक्तिं मुक्तिं च विन्दति व्रतसम्पूर्णतार्थाय गामेकां वृषभं शिवे शिवाय वा द्विजायाथ दत्त्वा चाशि प्रयोजयेत् ईश्वर उवाच दधिक्षीरमध्वाजसशर्कराभि शिवे नारिकेलाम्रजं वीरसारे सुगन्धोदकै पुष्पबिल्वादिभिर्मासमभ्यर्च मुक्त शिवे धूपदीपै वरान्ने शिवे पायसापूपशाकै सुताम्बूलनीराजनछत्रदानै प्रणामस्तव प्रक्रमैर्नत्तगेयैर्वरैश्चामरैरर्चको मत्प्रियः स्यात् ब्रह्माण्डमण्डलगतानि सुतीर्थषण्डान्यायान्ति मद्वृषवराण्डगतानि तत्र शृङ्गान्तरे तु निवसेदथ धर्मजालं तस्मात् प्रदोषसमये क्षणकृत्स्पृशेन्मां भूमौ पुत्रकलत्रमित्रसाहिता सत्रातिरात्रादिभिः यष्टारोत्र भवन्ति धान्यधनकैर्गोभिश्च नागाश्वकै प्रासादाम्बरभूषणं मम शिवे प्राप्य प्रसादोच्चयात् तस्मिन् तां प्रदिशामि सम्पदधिकां मुक्तिं प्रदोषार्चनात् आनन्दाम्बुजकन्द एष गिरिजे मन्दप्रदोषो मम मन्दारोत्तममालया सुमगने वृन्दारवृन्दोत्तमा सानन्दाम्बुधिवीचिमग्नरधया सम्पूजयन्ती द्रुतं कुन्दामन्दसुनिर्मलेन्दुशकलालङ्कारमीशे तदा शशिखण्डशिखण्डखण्डपर्शुं विधिमुण्डामलकुण्डलेशमालं घनकोदण्डधरं त्वत्खण्डबिल्वै प्रकटोच्चण्डताण्डवं समर्चनेमु शतमखमुखमुख्यलेखजालाः सुमुखा एव नमन्ति शङ्कराङ्घ्रिं सकलघौघहरे प्रदोषकाले प्रमथायल्लकलिङ्गकेन हृष्टा इति श्रीशिवरहस्यान्तर्गते शनिप्रदोषमहिमावर्णनं सम्पूर्णम्।